नमस्कारः। अद्य भारतसर्वकारस्य मानवसंसाधनविकासमन्त्रालयेन प्रायोजितायाम् ई-पाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अयि भो मित्राणि, अद्य विषयः वर्तते ज्योतिषगणितम्। एवञ्च पत्रं वर्तते नवमं पत्रं पञ्चसिद्धान्तिका। एवञ्च पाठः वर्तते 31 पाठः सिद्धान्तपञ्चकस्य तुलनात्मकम् अध्ययनम्। अयि भो मित्राणि, यथा वयं जानीमः यत् सिद्धान्तस्कन्धे वा सिद्धान्तस्कन्धपरम्परायां वस्तुतः पुस्तकानाम् आधिक्यं वर्तते। तत्र तेषां मध्ये अत्र पुस्तकं वर्तते पञ्चसिद्धान्तिका, यत्र पञ्चानां सिद्धान्तानां वर्णनं मुख्यत्वेन वर्णितं वर्तते। अस्यैव सम्बन्धे अद्य वयं पठामः। पश्यन्तु तावत् अस्य पाठस्य वस्तुतः बहूनि उद्देश्यानि सन्ति, येषां परिपूर्तिः पाठस्यास्य अध्ययनेन भविष्यति। अतः अत्र प्रथमं तावत् उद्देश्यानां संक्षेपेण वर्णनं मया क्रियते। यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते पञ्चसिद्धान्तानां स्वरूपावगमने दक्षता समागमिष्यति, अर्थात् पञ्चानां सिद्धान्तानां विषये सम्यक्तया ज्ञास्यति। अर्थात् सूर्यसिद्धान्ते के विषयाः वर्णिताः सन्ति, रोमक सिद्धान्ते के विषयाः वर्णिताः सन्ति, अनेनैव प्रकारेण पौलिसादि सिद्धान्तेषु के विषयाः वर्णिताः सन्ति, तेषां कीदृशं स्वरूपं वर्तते, आधुनिके समाजे वा आधुनिकी परम्परायां तेषां कीदृशं महत्त्वं वर्तते इत्यादिकानां विषयाणां मर्मभेदने क्षमः भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते ग्रहगणितपरम्परायां पञ्चसिद्धान्तिकायाः वैशिष्ट्यज्ञाने नैपुण्यम् आगमिष्यति। अर्थात् यथा मया उक्तं वर्तते यत् ग्रहगणितपरम्परायां वस्तुतः पुस्तकानाम् आधिक्यं वर्तते। तेषां मध्ये बहूनि पुस्तकानि सन्ति, यथा सूर्यसिद्धान्तः, सिद्धान्तशिरोमणिः, पञ्चसिद्धान्तिका, अनेनैव प्रकारेण करणग्रन्थानामपि आधिक्यं वर्तते, यथा ग्रहलाघवं, केतकी ग्रहगणितम् इत्यादयः। अनेनैव प्रकारेण पञ्चसु सिद्धान्तेषु कः सिद्धान्तः कीदृशः इति ज्ञाने दक्षता आगमिष्यति। वस्तुतः उक्तं वर्तते पञ्चसिद्धान्तिकायां स्फुटतरः सावित्रः, अर्थात् आधुनिके समाजे या वर्तमानकाले सूर्यसिद्धान्तस्य महन् महत्त्वं वर्तते। अस्य स्फुटत्वमपि अस्माकं समाजे देशे च सर्वे जानन्ति एव। सूर्यसिद्धान्तानुरोधेन आगतग्रहाः दिक्तुल्यतां यान्ति। तुलनात्मकदृष्ट्या पञ्चसिद्धान्तानां समीक्षणे दक्षता आगमिष्यति। वस्तुतः सूर्यसिद्धान्त, रोमक सिद्धान्त, सूर्यसिद्धान्त, पौलिससिद्धान्त, अनेनैव प्रकारेण वस्तुतः सिद्धान्तयोर्मध्ये वा सिद्धान्तानां मध्ये किमन्तरं वर्तते, तेषां ग्रहाणेन प्रक्रिया कीदृशी वर्तते, ग्रहाणेन प्रक्रियायां किं वैभिन्यं वर्तते इत्यादिकानां बहुप्रश्नानां समाधाने दक्षता आगमिष्यति। अयि भो मित्राणि, इदानीं वयं पाठस्य परिचयं शृणुमः। दत्तावधानेन शृण्वन्तु। अद्य ज्योतिषशास्त्रस्य सिद्धान्तपरम्परायां विविधाः ग्रहगणितीयसिद्धान्ताः अस्माकं समक्षे समागताः सन्ति। सिद्धान्तपरम्परायां सर्वप्रथमम् आर्यभट्टेन 4th शताब्द्याम् आर्यभटीयनामकः ग्रन्थः विरचितः। परन्तु आर्यभटात् प्राक् के सिद्धान्ताः आसन् इति ज्ञानं ज्योतिर्वित्सु स्पष्टतया नासीत्। अयि भो मित्राणि, भवन्तः जानन्ति एव यथा ग्रहगणितपरम्परायां वस्तुतः प्रकारत्रयेण ग्रहाणाम् आनयनं भवति। कथम् इति मया विविच्यते। प्रथमं तावत् सिद्धान्तानुरोधेन। सिद्धान्ते किं क्रियते, यात् सृष्ट्यारम्भात् वा कल्पारम्भात् यस्मिन् स्कन्धे वा यस्मिन् मार्गे ग्रहाणाम् आनयनं क्रियते तस्य स्कन्धस्य संज्ञा सिद्धान्तस्कन्ध इति क्रियते। तदनन्तरं यस्मिन् स्कन्धे युगादितः गणना क्रियते, अर्थात् युगात् आरभ्य इष्टदिनं यावत् चेत् ग्रहाणाम् आनयनं क्रियते, अर्थात् युगारम्भतः यस्मिन् स्कन्धे ग्रहाणां गणना क्रियते तस्य तन्त्र इति संज्ञा क्रियते।
इष्टसकाद आरभ्य इष्टदिनं यावत् अस्मिन् स्कन्धे गणना क्रियते तस्य करणसंज्ञा इति विद्वद्भिः कृतं वर्तते। अनेनैव प्रकारेण सिद्धान्तस्कन्धे यत्र सिद्धान्तशब्दस्य प्रयोगः कृतं वर्तते अर्थात् सूर्यसिद्धान्तः, इदं सिद्धान्तः, तत् सिद्धान्तः यथा बहवः सिद्धान्तग्रन्थाः अत्र वर्णिताः सन्ति तस्मिन्नेव मार्गे किं भवति यत्र सिद्धान्तस्य प्रयोगः वर्तते तत्र गणना कीदृशं भवति यत् सृष्ट्यारम्भात् कल्पारम्भात् क्रियते इति। अतएव अस्यां दिशि पञ्चमशताब्द्यां त्रिस्कन्धमर्मज्ञेन वराहमिहिरेण प्रयासः विहितः। तत्र तस्मिन् काले विद्यमानानां विविधान्यं सिद्धान्तानाम् अवलोकनं तैः कृतम्। तेषु विविध सिद्धान्तेषु प्रचलितेषु ये प्रमुखाः आसन् तेषां पञ्चानां संकलनं वैशिष्ट्यवर्णनं च ग्रहगणितपद्धतिनिरूपणं च तैः कृतं वर्तते। ते च प्रमुखाः पञ्चसिद्धान्ताः आसन्। पश्यन्तु तावत् कीदृशं। प्रथमं तावत् पञ्चसिद्धान्ते के सिद्धान्ताः वर्णिताः सन्ति तेषां स्वरूपम् अत्र मया एकम वृक्षचित्रमाध्यमेन प्रस्तूयते। प्रथमं वर्तते पैतामह सिद्धान्तः, तदनन्तरं सौरसिद्धान्तः, तदनन्तरं वसिष्ठ सिद्धान्तः, तदनन्तरं रोमक सिद्धान्तः, तदनन्तरं पौलिस सिद्धान्तश्च। अस्मिन् क्रमे वयम् एतेषां सिद्धान्तानां वर्णनं प्राप्स्यामः। इतः पूर्वं वाराहमिहिरेण स्पष्टतया प्रोक्तं यत् पूर्वाचार्यमतेभ्यो यद्यत् श्रेष्ठं लघुस्फुटं बीजं तत्तद्दिहाविकलमहं रहस्यम् अभ्युद्यतो वक्तुम्। आशयोऽयं विद्यते यत् पूर्वसिद्धान्तानां संकलनमेव वाराहमिहिराचार्येण विहितम्। तदनन्तरं ज्योतिषशास्त्रस्य ये प्रवर्तकाः आचार्याः आसन् तेषां क्रमवर्णनं तु यथा प्राप्यते। इत्थं शृण्वन्तु। ब्रह्माचार्यो वसिष्ठोत्रिर्मनुः पौलस्त्यरोमसौ मरीचिरङ्गिराव्यासो नारदः सौनको भृगुः च्यवनो यवनो गर्गः कश्यपश्च पराशरः अष्टादशैते गम्भीरा ज्योतिषशास्त्रप्रवर्तकाः। वस्तुतः प्रवर्तकानां किं महत्त्वं वर्तते, का आवश्यकता वर्तते अस्य ज्ञानस्य। अद्य यथा ज्योतिषस्य स्वरूपम् अस्माकं समाजे वर्तते तस्य प्राचीनकाले कीदृशं स्वरूपम् आसीत् इत्यस्य ज्ञानस्य आवश्यकता अपेक्षते। अद्य गणकाः ज्योतिषशास्त्रज्ञाः किं कुर्वन्ति, ते तु वेदादि यन्त्रसहाय्येन वेदं कृत्वा ग्रहाणां स्थितिमानादिकानां विवेचनं कुर्वन्ति। परञ्च प्राचीनकाले कीदृशं स्वरूपम् आसीत्, तस्मिन् काले यन्त्राणाम् अभावात् जनाः वा गणकाः केवलमेव गणितमाध्यमेन ग्रहाणां स्पष्टीकरणं कुर्वन्ति स्म। इदानीं तेषां सहाय्येन अर्थात् यन्त्राणां सहाय्येन सरलतया यन्त्रानुरोधेन यथा अद्य संगणकस्योपलब्धिः वर्तते, आधुनिकवेदयन्त्राणाम् अपि उपलब्धिः वर्तते। अतः अनयोः सहाय्येन ग्रहाणां स्थितिमानादिकानां विवेचनं सारल्येन भवितुमर्हति। परञ्च प्राचीनकाले ये गणकाः आसन्, ये गणितीयसूत्राणां निदर्शनं कृतं, तदनुरोधेन अद्य वयं गणितीयप्रक्रियायां वा वेदप्रक्रियायां दक्षाः सन्ति। अतः तेषां ये आसन् प्रवर्तकाः, अतः तेषां ज्ञानम् आवश्यकं मत्वा अत्र तेषां निदर्शनं कृतं वर्तते। तत्र प्रमुखानां पञ्चसिद्धान्तानां विवरणं तत्र प्राप्यते। तद्यथा पौलिस रोमक वासिष्ठ शौरपैतामहस्तु पञ्चसिद्धान्ताः पञ्चभ्यो द्वावाद्यौ व्याख्यातौ लाटदेवेन। वस्तुतः किं भवति, एतेषां पञ्चसिद्धान्तानां स्थापनं कालक्रमानुसारेण नास्ति। यतोहि एतेषु पैतामह सिद्धान्तः प्राचीनतमः वर्तते। यतोहि विष्णुधर्मोत्तरपुराणे शाकल्यसंहितायां तस्य चर्चा प्राप्यते। ऐतिहासिकदृष्ट्या तु तेषां क्रमः एवं भवितुमर्हति। पश्यन्तु किं भवति। प्रथमं तावत् पैतामहसिद्धान्तः। पैतामहसिद्धान्तानन्तरं सौरसिद्धान्तस्य रचना बभूव। तदनन्तरं वसिष्ठसिद्धान्तः अस्माकं समाजे समागच्छति स्म। तदनन्तरं रोमकसिद्धान्तः, अर्वाचीनं वर्तते पौलिस सिद्धान्तः।
किं वर्तते पंचसिद्धान्तिकायाम् एतेषामेव पंचसिद्धान्तानां वर्णनं तत्र आचार्यैः मुख्यत्वेन विहितम्। पंचसिद्धान्तिकायाम् 18 अध्यायाः सन्ति। इयं पंचसिद्धान्तिका 18 अध्यायेषु विभक्तमस्ति। तत्र क्रमेण कस्मिन् अध्याये कस्य सिद्धान्तस्य चर्चा वर्तते, केषां केषां विषयाणां वर्णनं वर्तते, अस्य वर्गीकरणं यथा वयं कर्तुं शक्नुमः। पश्यन्तु तावत् अत्र सारणी, इयं सारणी, अत्र क्रमः वर्तते, क्रमाङ्कः वर्तते, अध्यायः वर्तते, सिद्धान्तानां नामोऽपि वर्तते, एवं च प्रतिपादितसिद्धान्ताः अपि वर्णिताः सन्ति। प्रथमे अध्याये वा प्रथम अध्यायस्य नाम वर्तते करणावतारः। अत्र करणावतारे किं वर्णितं वर्तते? पौलिशरोमकौ सिद्धान्तौ वर्णितौ वर्तेते। अत्र पौलिश सिद्धान्ते के विषयाः वर्णिताः सन्ति, रोमक सिद्धान्ते के विषयाः वर्णिताः सन्ति। वस्तुतः सिद्धान्ते किं वर्णितं वर्तते यत् अत्र ग्रहाणां स्फुटीकरणं यथा सिद्धान्त शिरोमणौ प्रतिपादितं वर्तते तादृशं नैवास्ति, यथा सूर्यसिद्धान्ते वर्णितं वर्तते तादृशं नैवास्ति। तत्र केवलमेव निदर्शनमेव वर्तते यत् ग्रहाणां संसाधनं कथं क्रियते, मुख्यत्वेन सूर्यचन्द्रयोः स्पष्टीकरणं कथं भवति इत्यस्यापि वर्णनं वर्तते। तदनन्तरं समायाति द्वितीयः अध्यायः। द्वितीये अध्याये किं वर्तते? नक्षत्रादिपरिच्छेदः वर्तते। अस्य नाम वर्तते नक्षत्रादिपरिच्छेदः। अत्र वसिष्ठसिद्धान्तस्यैव वस्तुतः मुख्यत्वेन वर्णनं वर्तते। वसिष्ठसिद्धान्तः अस्मिन्नेव अध्याये वर्णितमस्ति। तृतीयः अध्यायः वर्तते ग्रहगतिसमीक्षणम्। ग्रहगतिसमीक्षणे किं वर्णितं वर्तते, के विषयाः वर्णिताः सन्ति, कानि कानि अत्र मुख्यतत्त्वानि सन्ति, तस्य वर्णनं वर्तते। अर्थात् ग्रहाणां कीदृशी गतिः भवति, तेषां गत्यादीनाम् आनयनं कथं क्रियते इत्यादिकानाम्। अस्मिन् अध्याये वस्तुतः किं वर्णितं वर्तते? पौलिशसिद्धान्तः। तदनन्तरं वर्तते चतुर्थः अध्यायः करणाध्यायः। अत्र करणाध्याये त्रिप्रश्नसम्बन्धिनो विषयाः वर्णिताः सन्ति। अत्र केच सन्ति त्रिप्रश्नाः। अस्मिन् सम्बन्धे कथयति आचार्य भास्करः स्वकीये सिद्धान्ते सिद्धान्तशिरोमणौ जगुर्विदोदः किलत्कालतन्त्रं दिग्देशकालावगमोऽत्रयस्मिन् त्रिप्रश्ननाम्नि प्रचुरोक्तिधाम्नि ब्रुवेधिकारं तमसेशसारम् इत्यादयः। अनेन प्रकारेण अत्र दिग्देशकालसम्बन्धी प्रश्नाः वर्णिताः सन्ति। अत्र अस्मिन् अध्याये सूर्यसिद्धान्तस्य वर्णनं मुख्यत्वेन कृतमस्ति। तदनन्तरं समायाति पञ्चमः अध्यायः। पञ्चमे अध्याये सतीदर्शनम् अस्य वर्णनं वर्तते। अत्र सामान्यत्वेन अत्र नास्ति कस्यापि विशेषवर्णनं। षष्ठे अध्याये चन्द्रग्रहणस्य वर्णनं वर्तते। एवं च मुख्यत्वेन पौलिशसिद्धान्तानुसारेण अत्र ग्रहणस्य निदर्शनं कृतमस्ति। सप्तमे अध्याये किं वर्तते? सप्तमे अध्याये रविग्रहणं वर्णितं वर्तते। अर्थात् रविग्रहणस्य किं स्वरूपं भवति, छाद्यत्वेन कः तिष्ठति, छादकत्वेन कः तिष्ठति, कुतः चन्द्रः समागच्छति, केन प्रकारेण सूर्यं पिधत्ते इत्यादिकानां विषयाणां वर्णनम् अत्र वर्तते। अत्र रविग्रहणे कस्य मतेन रविग्रहणस्य चर्चा वर्तते? तदा पौलिश सिद्धान्तानुसारेण। तदनन्तरं वर्तते अष्टमो अध्यायः। अत्रापि रविग्रहणस्य वर्णनं वर्तते। रोमक सिद्धान्तानुसारेण अत्र वैशिष्ट्येन वा विशेषतया अत्र रविग्रहणस्य चर्चा कृतमस्ति। तदनन्तरं वर्तते नवमोऽध्यायः। नवमेऽध्यायेपि सूर्यग्रहणस्य चर्चा वर्तते, परं च इदं ग्रहणं सूर्यसिद्धान्तानुरोधेन कृतं वर्तते। तदनन्तरं वर्तते दशमोऽध्यायः। दशमे अध्याये किं वर्णितं वर्तते? अर्थात् चन्द्रग्रहणं। चन्द्रग्रहणं केन मतेन वर्णितं वर्तते? सूर्यसिद्धान्तानुरोधेन। तदनन्तरम् एकादशो अध्यायः। चन्द्रग्रहणम् अनुवर्णनम् अत्रापि सूर्यसिद्धान्तानुरोधेनैव वर्णनं कृतं वर्तते। अनेन प्रकारेण अत्र द्वादशो अध्यायः वर्तते। द्वादशे अध्यायेपि वस्तुतः पातादिकानां संसाधनं कृतमस्ति पैतामहसिद्धान्तानुरोधेन। अनेन प्रकारेण विभिन्नेषु अध्यायेषु यथा त्रयोदशे अध्याये त्रैलोक्यसंस्थानस्य वर्णनं वर्तते, चतुर्दशे अध्याये यन्त्राणां वर्णनं वर्तते, पंचदशे अध्याये ज्योतिषोपनिषदाध्यायः वर्तते, तत्तु सूर्यसिद्धान्तानुसारेण वर्तते। अनेन प्रकारेण अष्टादशाध्यायेषु ताराग्रह स्फुटीकरणादिकानां विषयाणां वर्णनं वर्तते। अत्र इदं विचारणीयं भवति यत् विविधेषु पंचसु सिद्धान्तेषु सूर्यसिद्धान्तः प्रमुखः वर्तते। अतएव विस्तृतया तस्यैव मतस्य पलावनम् अधिकतया जातम्। मध्यवर्तिषु अध्यायेषु
विविधानाम् अन्यानां सिद्धान्तानां विषयाः अपि गुम्फिताः सन्ति, परन्तु सौरपक्ष एव एषु समीचीनतर इति एवं प्रतिपादितो वर्तते। कथयति आचार्य वाराहमिहिरः, पौलिसतिथिः स्फुटोऽसौ तस्यासन्नस्तु रोमकः प्रोक्तः स्पष्टतरः सावित्रः परिशेषौ दूरविभ्रष्टौ। अस्मिन्नेव श्लोके स्फुटमेव ध्वनति यत् परिशेषौ दूरविभ्रष्टौ वर्तते। प्रायेण सर्वेषां सैद्धान्तिकविषयाणां यथा अहर्गणसाधनानन्तरं पञ्चाङ्गसाधनं, स्फुटग्रहसाधनं, वेदसंस्कार इति प्रभृतयः विषयाः वाराहमिहिरेण प्रतिपादिताः सन्ति। ग्रहण, चन्द्रशृङ्गोन्नति इत्यादीनां विवेचनम् अपि अत्र विहितं वर्तते। वेदविधेरपि निरूपणं ग्रहदर्शनकालांशादीनां निरूपभावसरे कृतमस्ति। अतः एतेषां पञ्चसिद्धान्तानां ग्रहगणितपद्धतिः समासेन समालोचिता वर्तते। अत्र अस्मिन् पाठे किं वर्णितं वर्तते दत्तावधानेन शृण्वन्तु। किं वर्णितं वर्तते अत्र अस्मिन् अध्याये? वस्तुतः अत्र अस्मिन् अध्याये सूर्यसिद्धान्तस्य वर्णनं मुख्यत्वेन वर्तते। तदनन्तरं वस्तुतः पाठस्यास्य अध्ययनात् पूर्वं कानिचित् पारिभाषिकपदानि सन्ति, येषां ज्ञानम् आवश्यकं मत्वा तेषां निदर्शनम् अत्र संक्षेपेण मया क्रियते। दत्तावधानेन शृण्वन्तु। अत्र प्रथमं पदं वर्तते द्युचरः। द्युचरः अर्थात् ग्रहः। तदनन्तरं वर्तते सावित्रः। वस्तुतः सावित्री सूर्यस्यैव अपरनाम वर्तते। तदनन्तरं वर्तते छेद्यकं। छेद्यकम् अर्थात् परिलेखः। वस्तुतः छिद्यन्ते गोलविषयकाः संशयाः अनेन इति छेद्यकः व्युत्पत्तिदृशा अस्य वर्णनं प्राप्यते। तदनन्तरं वर्तते करणं। सकाधारित ग्रह गणित सिद्धांत खंडम करणसंज्ञया अभिहितो भवति। तदनन्तरं वर्तते अहर्गणः अर्थात् अहनाम इत्युक्ते दिनानां गणः इत्युक्ते समूहः। अस्यापि चर्चा अग्रिमेषु अध्यायेषु भविष्यति यत् किन्नाम अहर्गणः, वस्तुतः केन प्रकारेण अहर्गणस्य साधनं भवति, कथम अहर्गणे सामान्यदिवसस्यैव अस्माभिः ग्रहणं क्रियते, कथम अस्य कोपयोगः वर्तते इत्यादिकानां विविधविषयाणां चर्चा मुख्यत्वेन भविष्यति अत्र अग्रिमे पाठे। वस्तुतः अत्र क्रमेण पैतामह सिद्धान्तस्य समीक्षणं मया क्रियते, अर्थात् पैतामह सिद्धान्ते के विषयाः सन्ति, अस्य कीदृशं महत्त्वं वर्तते शृण्वन्तु। पञ्चसु अयं सिद्धान्तः प्राचीनतमः वर्तते। अस्य कालः वेदाङ्गज्योतिस्तुल्य एव स्वीक्रियते। सिद्धान्तेऽस्मिन् नक्षत्रानयनं घनिष्ठातो क्रियते। वेदाङ्गज्योतिषसदृशम् एव अत्रापि ग्रहगणितं स्वीकृतम्। अतः तत्र दृक्साम्यत्वं नासीत् इति केवलं पञ्चभिः आर्याभिः एवास्य वर्णनं पञ्चसिद्धान्तिकायां प्राप्यते। पैतामह सिद्धान्तस्य शककालः 20+400 शकपूर्वं स्वीक्रियते। इदमपि ज्ञायते यत् वाराहमिहिरकालेन अनेन सिद्धान्तेन ग्रहसाधनं न भवति स्म। भाष्यकारैः क इति आर्यभटपदेन पितामह सिद्धान्तस्य एव ग्रहणं कृतमस्ति। अतः वेदाङ्गकालानन्तरम् आर्यभट प्रथमाविर्भावात् प्रागेव पैतामह सिद्धान्तानुसारेण स्पष्टग्रहसाधनम् आचार्यैः कृतमस्ति। वस्तुतः पुराकाले अस्य सिद्धान्तस्य महान् प्रयोगः आसीत्, परन्तु यथा कालम् अस्य दृग्योग्यता बाधिता, अतः वाराहमिहिरेण अस्य विशिष्टा चर्चा न विहिता। ब्रह्मस्फुट सिद्धान्ते अस्य स्थूलत्वं प्रतिपादयिता प्रोक्तम् आचार्य ब्रह्मगुप्तेन। किं कथयति आचार्य ब्रह्मगुप्तः? ब्रह्मोक्तं ग्रहगणितं महता कालेन यत् खिलीभूतम् अभिधीयते स्फुटं तज्जिष्णुसुत ब्रह्मगुप्तेन संसाध्यं स्पष्टतरं बीजं नलिकादि यंत्रेण तत्संस्कृतः ग्रहेभ्यः कर्तव्यो निर्णयादेश। वस्तुतः किं भवति? पैतामह सिद्धान्तस्य एव श्लोकः 12 प्रतिपादिताः सन्ति। आचार्येण तत्र विषयाः वर्णिताः सन्ति, यथा अहर्गणानयनं। वस्तुतः अहर्गणानयनस्य चर्चा 12 अध्याये वर्तते। तत्र सूर्यसिद्धान्तस्यापि वर्णनं कृतं वर्तते। सूर्यसिद्धान्ते एव वस्तुतः परंपरया केन प्रकारेण अहर्गणानयनं भवेत्, ग्रहाणां संसाधनं कथं भवेत् इत्यस्य वर्णनं कृतमस्ति। अन्येषु अध्यायेषु केवलमेव यथा तथा विषयाणां वर्णनं प्रतिपादितं वर्तते। तत्र एका श्रृंखला निबद्धा न वर्तते। अतः
तदनन्तरं समायाति तिथि रविचन्द्र नक्षत्रादीनां साधनं व्यतिपात ज्ञानं दिनमानानयनम्। अत्र वर्षमान विषये प्रोक्तमस्ति यत् रविशशिनोः पञ्चयुगं वर्षाणि पितामहोपदिष्टानि अधिमासस्त्रिंशद्भिर्मासैः त्रिषष्ठ्याम्। अधिमास 6 दिनादिकानां विषये कथयति आचार्यः यत् द्यूनं सकेन्द्रकालं पञ्चभिरुद्धृत्य शेषवर्षाणां द्विगुणं माघसिताद्यं कुर्याद्द्विगुणस्तदहन युदयात्। दिवसमान विषये किं कथयति द्विघ्नं शशिरसं भवतं द्वादशहीनं दिवसमानम्। अत्र मुख्यत्वेन एतेषाम् एव विषयाणां वर्णनं वर्तते, परञ्च विस्तृतं वर्णनम् अत्र न प्राप्यते। तदनन्तरं समायाति सूर्यसिद्धान्तः। अयमेव सिद्धान्तः वस्तुतः क्रमानुसारेण ग्रहाणां निदर्शनं, ग्रहाणां संसाधनस्य निदर्शनं कथं भवेत्, ग्रहाणां स्पष्टीकरणं कथं भवेत् इत्यस्य विशद विवेचनम् अस्मिन्नेव सिद्धान्ते वर्णितं वर्तते। पंचसिद्धान्तिकायां पंचसिद्धान्तेषु अस्पष्टतरः दृक्तुल्यः सावित्रः इति प्रतिपादितः वर्तते। वस्तुतः जानीनो वयं यत् सूर्यसिद्धान्तः त्रिविधः। प्रथमस्तावत् आर्षः, तदनन्तरं समायाति किम् आर्षग्रन्थात्, अर्थात् भगवान् सूर्येण प्रोक्तं वर्तते सूर्यसिद्धान्तः। अर्थात् अत्र सूर्यसिद्धान्तस्य प्रथमे एव अध्याये प्रोक्तं वर्तते किम्, अर्थात् भगवान् सूर्यः स्वयमेव अत्र मयासुराय उपदिशति या मयासुरम् उपदिशति, कथयति किम् यत् तोषितस्तपसा तेन प्रीतस्तस्मै वरार्थिने ग्रहाणां चरितं प्रदान मयाय सविता स्वयं इत्यादयः। द्वितीयस्तु वर्तते पंचसिद्धान्तिका समकालिकः। तृतीयः वर्तते अर्वाचीनः सूर्यसिद्धान्ताख्य ग्रन्थरूपः। अधिमासानयने वर्षानयने च सर्वेषां ग्रहाणां साधन स्पष्टीकरण विधौ चास्य सूक्ष्मत्वं प्रतिपादितम् आचार्येण। कथयति किम् पौलिसतिथि स्फुटोऽसौ तस्यासन्नस्तु रोमुखः प्रोक्तः स्पष्टतरः सावित्रः परिशेषौ दूरभिभ्रष्टौ इत्यनेन प्रकारेण। आधुनिक समुपलब्ध सूर्य सिद्धान्ते प्राच्यापेक्षया मानेषु भेदो दृश्यते, परं कालभेदोऽत्र केवलः इति प्रतिपादन पुरस्सरं येन केनापि परवर्ती काले नवीन सूर्य सिद्धान्तं संकलित इति अनुमीयते। पंचसिद्धान्तिकायां सर्वेषां ग्रहाणां साधनं केवलं सूर्य सिद्धान्तेनैव कृतम्। एतेन ज्ञायते यत् यत् काले सौरपक्ष एव अस्पष्टग्रह साधने सर्वोपयुक्तः दृक्तुल्यः अस्पष्टतमश्च आसीत्। पंचसिद्धान्तिकायाः 9, 10, 16, 17 चाध्यायेषु सर्वेषां सौरपक्षीयमानानां संकलनं सूर्यसिद्धान्तरीत्या कृतम्। सौररीत्या एव ग्रहाणेन विधिरपि प्रतिपादितः वर्तते। शङ्करबालकृष्ण दीक्षित महोदयानुसारेण सौररीत्या समानीतानां करणारंभकालीन ग्रहस्थितीनां मध्याह्नकालिकानां वर्णनं वस्तुतः 27+400 शके चैत्रकृष्ण चतुर्दशी तिथौ रास्यादीनि मानानि संकलितानि। तत्र यथा सूर्यः मीने वर्तते 27 अंशे 27 कलायां 20 विकलायां, चन्द्रस्यैव वर्णनं वर्तते, अर्थात् मीनराशौ 20 अंशे 11 कलायां 16 विकलायां। भौमस्यापि स्थितिः ईदृशी एव वर्तते, अर्थात् मिथुनराशौ वस्तुतः 15 अंशे 35 कलायां चतुर्विकलायाम्। अनेनैव प्रकारेण अत्र शनि प्रभृति ग्रहाणां वर्णनं तत्र वर्णितं वर्तते। एवं ग्रन्थस्य 9मे अध्याये 5मे पद्ये राहुर्गतिर्निरूपिता वर्तते। इत्थं तत्काले सौर्यसिद्धान्तात् ग्रहस्पष्टीकरण परंपरा एव सुदृढ़ा आसीत् इति निर्णये न कश्चन सन्देहस्य अवसरः। सूर्यसिद्धान्तम् अधिकृत्य एव ग्रहस्पष्टीकरण परंपरायाः स्वर्णकालः प्रारब्धः। अलबरुनि बेवरादि पाश्चात्यविदां मतानुसारेण वाराहमिहिर संकलित सूर्यसिद्धान्तस्य संकलनकर्ता लाटदेवो वर्तते। तथा हि पंचसिद्धान्तिकायां प्रोक्तमस्ति द्विगुणादीन वाराप्तिर्द्विगुणोऽपि देशकालसम्बद्धः लाटाचार्येणोक्तं यवनपुरे अर्धास्तगे सूर्ये। पंचसिद्धान्तोक्तेन सूर्यसिद्धान्तेन शर्वाणि मानानि मध्यरात्रिकालिकानि युगपत् किं भवति यत् युगपद् पद्धति आश्रितानि च सन्ति। विविध सूर्यसिद्धान्तैः मानेषु विविधाः भेदाः दृश्यन्ते। तेषां समीक्षणे ज्ञायते यत् पंचसिद्धान्तोक्ताः सूर्यसिद्धान्तः भिन्नः वर्तते। तदनन्तरं समायाति वसिष्ठसिद्धान्तः। ब्रह्मणः प्राप्त ज्ञानं परम्परया वसिष्ठेन प्राप्तमिति परम्परा अवलोकनेन स्पष्टतया परिज्ञायते। ग्रहस्पष्टीकरणोपक्रमे वाराहमिहिरोऽपि
किं कथयति सिद्धान्तं दूरविभ्रष्टं निर्दिशति। पैतामह सिद्धान्तवदेव अत्रापि सूर्यचन्द्रमसोः एव गतिविवेचनं वर्तते। वर्तमान पंचसिद्धान्तिकायां केवलं पंचकारिकाः सन्ति। वस्तुतः 50 शके ब्रह्मगुप्त काले द्वौ वसिष्ठ रोमकौ सिद्धान्तौ आसन् इति वर्णनं प्राप्यते। ग्रहगणिते वसिष्ठ सिद्धान्तस्य प्रयोगः न भवति स्म। लघु वसिष्ठ सिद्धान्त नाम्ना 94 श्लोकानां संकलनं काशीतः प्रकाशितमस्ति। वाराहमिहिरानुसारेण सिद्धान्तोऽयं तत्काले समीचीनः प्रकाशितमस्ति। वाराहमिहिराचार्यानुसारेण सिद्धान्तोऽयं तत्काले समीचीनः नासीत्, अर्थात् दृग्योग्यो नासीत्। तदनन्तरं ग्रन्थस्य द्वितीये अध्याये चर्चा प्राप्यते यत् आहत्य 60 श्लोकाः अस्य सिद्धान्तस्य वस्तुतः मुख्यतः सन्ति। लघुवसिष्ठ सिद्धान्ते इदं वर्णनं प्राप्यते यत् वसिष्ठेन माण्डव्यादिदं ज्ञानं प्राप्तं। रङ्गनाथेन गूढार्थ प्रकाशिकायां लघुवसिष्ठ सिद्धान्त नाम्ना वृद्धवसिष्ठ सिद्धान्त नाम्ना च श्लोकद्वयम् उद्धृतं। ब्रह्मस्फुट सिद्धान्तस्य 11 अध्याये वसिष्ठ सिद्धान्तस्य चर्चा एवं प्राप्यते। दत्तावधानेन शृण्वन्तु। युक्त्यार्यभट्टेन प्रत्येकं दूषणानि योज्यानि श्रीश्रेण प्रभृतीनां काञ्चिदन्यानि वक्ष्यामि। लाटात् सूर्यशाङ्कौ मध्याबिन्दुच्च चन्द्रपातौ च कुजबुध शीघ्र बृहस्पति शीतशीघ्र शनैश्चरान् मध्यान् युगयात् वर्षभगणात् वसिष्ठात् द्विजनन्दी कृतपादात् मंदोच्च परिधिपात स्पष्टीकरणात् धम आर्यभटात् श्रीशेण गृहीत्वा रक्षोच्च यमरोमकाः कृतः कन्था एतान्येव गृहीत्वा वसिष्ठो विष्णुचन्द्रेण। अनेन प्रकारेण समायाति रोमक सिद्धान्तः। ऐतिहासिक दृष्ट्या किं भवति यत् नारायणेन यत् सूर्याय प्रोक्तं तदेव रहस्यं ब्रह्मणः सापात् यवजातिषु जातेन सूर्येण यद् रोमक आयोपदिष्टं यच्च रोमकेन रोमकनगरे विस्तारितं सैव रोमक सिद्धान्तः। मूल रोमक सिद्धान्त एव पंचसिद्धान्तिका काले आसीत्। पंचसिद्धान्तिकायाम् अस्य विशद विवेचनमपि प्राप्यते। अनेन सिद्धान्तेन 27+4 शकात् अहर्गणं स्वीकृत्य ततो ग्रहसाधनं विहितं। तथा च प्राचीन सिद्धान्तापेक्षया रोमक सिद्धान्तस्य वर्षमानं किं भवति यत् 65+300 दिनं 14 घटिका 48 फलानि 10 विफलानि सूक्ष्मतरं वर्तते। अतो अस्य सिद्धान्तस्य अर्वाचीनत्वं सूक्ष्मत्वासन्नं च प्रतिपादितं वर्तते। भारतीय ज्योतिषस्य इतिहासे आचार्य लोकमणि दहाल महोदयेन रोमक सिद्धान्त प्रसंगे यवनदेशीयः ग्रीक गणकः हिपार्कसाख्यः स्मर्तव्यः इति। तस्य शककालः 28+200 वर्षपूर्वम् अभितः। अथ रोमक सिद्धान्तियो अहर्गणः वर्तते 87 वेदसंख्यं शककालमपास्य चैत्र शुक्लादौ अर्धास्तमिते भानौ यवनपुरे सोमदिवसाद्ये मासीकृते समासे द्विष्ठे सप्ताहतेष्ट यमपक्षैः लब्धे ऋतोधिमासे 30 घटिस्तिथि युतो द्विष्ठ रुद्रग्नः समनुसरो लब्धोना गुणक सप्तभिर्द्युगणः। अनेन प्रकारेण अत्र श्लोकानां वर्णनं तत्र अहर्गण साधने क्रियते। तदनन्तरं किं भवति रोमक सिद्धान्तियोऽयम् अहर्गणः अग्रिमे पंक्तौ कथयति। अत्र आचार्य स्वयमेव रोमक सिद्धान्ते वाराहमिहिर अहर्गणानयनं केन प्रकारे अर्थात् 87 वेद संख्यम् अस्मिन् श्लोके 87 वेद संख्यम् अयं शकः स्वीकृत्य चैत्र शुक्लादौ ग्रहाणां वर्णनं करोति। अग्रिमे किं भवति दत्तावधानेन शृण्वन्तु। कथयति आचार्य वाराहमिहिर कैश्चित्तु ब्रह्मगुप्तादिभिः रोमक पौलिसौ स्मृतिबाह्यौ इति निगद्यते। पाश्चात्य परंपरायाम् इदम् एकं मतम् आसीत् यत् हिपार्कस्य विविधेषु शिष्येषु पौलिसो कश्चन अनुवर्तकः आसीत्। तस्य अनुवर्तकाः सम्प्रति पौलण्डे निवसन्ति। इदमपि एकं मतमस्ति यद् गर्गो हि मुनिः पौलिसात् शास्त्रम् अधीत्य भारते प्रचारितवान्। यथा हि गर्गवचनं वर्तते मलेच्छः हि यवनस्तेषु सम्यक् शास्त्रमिदं स्थितं ऋषिवत्तेऽपि पूज्यन्ते किं पुनर्दैव विद्यः। वाराहमिहिरेण बहुत्र प्राहुर्यवनाः इत्यादि वचोभिः तेषां मतं समुपस्थापितम्। पंचसिद्धान्तिकायाः प्रथमे 8मे अध्याये रोमक सिद्धान्तस्य चर्चा वर्तते। तदनुसारेण 80+25 वर्षाणाम् एकं युगं वर्णितमस्ति। अत्र तत्र 50+100 अधिमासः। अनेनैव प्रकारेण
तितिक्षयाः अपि पठिताः सन्ति। पौलिस् सिद्धान्तेऽपि पौलिस् परम्परायाः सिद्धान्तः पौलिस् सिद्धान्तः वर्तते। ब्रह्मस्फुट सिद्धान्ते टीकाकर्तुः पृथुदक स्वामिना अस्य सिद्धान्तस्य उल्लेखः कृतः। इतिहासदृष्ट्या पश्चात् सिद्धान्तः पौलिस अलेक्जेंड्रिया नामके ग्रन्थे फलित विषयिणी चर्चा प्राप्यते। अनेन प्रकारेण भट्टोत्पल मतानुसारेण पुलिस सिद्धान्ते युग पद्धति उक्ता वर्तते। पुलिस सिद्धान्ते तेन उक्तं यत् 48 पादविहीना क्रमात् कृतादीनां तदनन्तरम् अष्टाब्दे कथयति किमाचार्यः 48 पादविहीना क्रमात् कृतादीनाम् अब्दास्ते शतगुणिता ग्रहतुल्ययुगं तदेकत्वम्। अनेन प्रकारेण तत्र वर्णनं कृतं वर्तते। निष्कर्षतया ज्योतिषशास्त्रस्य विकासः अनेन प्रकारेण ब्रह्मसिद्धान्ताद् आरभ्य सूर्यसिद्धान्तानुरोधेन पौलिस् सिद्धान्तादि ग्रन्थेषु वर्णितं वर्तते। अत्र यथा सिद्धान्तस्य स्वरूपं प्राप्यते तत्तु प्राचीनकालाद् एव वर्णितं वर्तते। तस्यैव वर्णनं पुनः वर्धितं रूपम् अद्य अस्माकं समाजे प्राप्यते। वस्तुतः अयि मित्राणि, इदानीं सारांशिकायाः अध्ययनम् अस्माभिः क्रियते। वस्तुतः पञ्चानां सिद्धान्तानां समीक्षणेन इदं वक्तुं शक्यते यत् सूर्यसिद्धान्तः अस्पष्टतमो वर्तते, पौलिसश्च अस्पष्टतरः। अन्येषां सिद्धान्तानां मानानि स्थूलानि एव सन्ति। पौलिस् सिद्धान्तस्य वैशिष्ट्यं वर्तते सूर्यचन्द्रयोः दैनिकी गति, तिथिसाधनं, चन्द्रपातानयनं। रोमक सिद्धान्ते च ग्रहभगणमानानि, अधिमास क्षयमासाधनं, सूक्ष्मवर्षज्ञानम्। अनेन प्रकारेण वसिष्ठ सिद्धान्ते, सौर सिद्धान्ते अनेनैव प्रकारेण विविध सिद्धान्तेषु सौरपक्षः दृढतमः समीचीनतमं च वर्तते। पौलिस् मतानुसारेण तिथिः स्पष्टः भवति। रोमक सिद्धान्तेऽपि किं भवति यत् रोमकेऽपि ईषदन्तरेण तुल्याः द्वौ शेषौ वसिष्ठ पैतामहौ तु स्थूलौ वर्तते। अनेन प्रकारेण येषां मध्ये अस्पष्टतरः सावित्रः सिद्धान्तः अर्थात् सूर्यसिद्धान्तः वर्तते। अतः अस्माकं समाजे वर्तमाने एव सूर्यसिद्धान्तस्योपलब्धिः मुख्यत्वेन वर्तते। अनेन प्रकारेण अत्रैव पाठस्यास्य परिपूर्तिः भवति इत्युक्त्वा प्रणमामि, विरमामि। जयतु संस्कृतं, जयतु भारतम्।